पूर्वे साध्याः सन्ति देवाः अद्भ्यः संहृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा वेदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिशरदिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्रह्मं जनयन्तो देवाग्रे तदब्रुवन्नाजस्वेवं ब्राह्मणो विद्यातस्य देवासन्वशे बृहस्पतिर्परिदीयातेन रक्षो हामित्रा अपवादमानः भञ्जन्सेनाः प्रमीणो जुगाजयन् अस्माकमिदवितानाम बलविज्ञाय सवीरः प्रवीरः सहस्वान्वाजी सहमानग्रहः अभिवीरो विसत्वा सहोजा जैत्रमिन्द्रतमानिष्ठ गोविता गोत्रविदं गोविदं वज्रबाहो जयन्तमजमपर्वणन्तमोजसा इमगुं सजाता अनुवीरैधमनिन्द्रगुंसकायो अनुसकुरवतम्मा अभिगोत्राणि सहसागाः मानोदयो वीरः शतमन्युरिन्द्रः शवनः वृतनाकाणिभ्योऽस्माकं सेनावत प्रियसो इन्द्र आशानेताभियादतायै क्षेत्राणापतये नमो नमः सौदाय हन्तेवनानापतये नमो नमो रोहिताय विवृषाणापतये नमो नमो भुवदये वायुस्काय उपतीनापतये नमो नमो मन्त्रिणे वाणय कृषाणापतये नमो नमो च भोगाय क्रमदेपतीनापतये नमो नमः कृष्णाय दयापतये सतरापतये नमो नमः सहमानाय निव्याधिनापतये नमो नमो निखाङ्गिणे कुवाय सेनानापतये नमो नमो चेतने परिचराय अरण्यानापतये नमो नमो वञ्चते परिवञ्चते सायोनापतये नमो नमः निगूतिमतिस्कराणापतये नमो नमः स्विकाय भ्योजयाक्षसयोषणापतये नमो नमः शिवभ्यो नकञ्चर्भ्यविकृन्तानापतये नमः नमः कृष्णगिरेगिरिराय कुरञ्चानापतये नमो नमः इमुमभ्यो धर्वाय विशवो नमो नमः आतन्वानेभ्यः प्रतिददाने विशवो नमो नमः आयचभ्यो च विशवो नमो नमो दुष्यद्भ्यो विद्वशवो नमो नमः स्वपद्भ्यो जाग्रवशवो नमो नमः शयानेभ्यः आसीने विशवो नमो नमः दिशभ्यो सावृशवो नमो नमः सभाभ्यः सभापति विशवो नमो नमः श्रीभ्यो विशवो नमो नमः आभ्यादेभ्यो विदते विशवो नमो नमः गणपतिं हति बहुधा विजायते दशयोनिं परिपश्यन्ति धीरा तस्मिन् हरस्तभुवनविश्वा जो देवेभ्यः आदिपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमोर्चाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रेतर ब्रुवन्नाजस्वेवं ब्राह्मणो विद्यादस्य देवासन्वसे श्रीसते लक्ष्मी सपत्न्यां बहुरात्रे पार्श्वे तत्राणिरूपस्मिनो व्यातं माश्नन्निकाणां महिकाणां सर्वलोकमहिकाणाम् आशो शिशानो मृगभो न भीमो गणागणः चौमणशैकणीनां पूजयामि जटाधराय नमः पूजयामि कैलासवासिने नमः पूजयामि वचिने नमः पूजयामि कठोराय नमः पूजयामि पुरान्तकाय नमः पूजयामि शांकाय नमः पूजयामि शुभारूढाय नमः पूजयामि धूलित विग्रहाय नमः पूजयामि समप्रियाय नमः पूजयामि स्वरमयाय नमः पूजयामि त्रयीमूर्तये नमः पूजयामि मनीश्वराय नमः पूजयामि सर्वज्ञाय नमः पूजयामि ओम परमात्मने नमः पूजयामि सोमलोचनाय नमः पूजयामि सूर्यलोचनाय नमः पूजयामि अग्निलोचनाय नमः पूजयामि यज्ञमयाय नमः पूजयामि सोमाय नमः पूजयामि पंचवक्त्राय नमः पूजयामि शिवाय नमः पूजयामि विश्वेश्वराय नमः पूजयामि वीरभद्राय नमः पूजयामि गणनाथाय नमः पूजयामि प्रजापतये नमः पूजयामि हिरण्यरेतसे नमः पूजयामि दुर्धर्षाय नमः।